सर्वमन्त्रात्मिके सर्वविश्वात्मिके कालिके मुग्धमन्दस्मितोधार वक्त्रस्फुरद्भोगताम्बूलकर्पूर दिव्यहालामदोत्वेलहेलालसच्चक्षुरान्दोलन श्रीसमाक्षिब्धकर्णैक नीलोद्बले नीलोद्बले निर्मले। श्यामले भूरिताशेषलोकाभिवाञ्छाफले श्रीफले श्वेतबिन्दुल्लसत्पाललावण्य निष्यन्दसन्दोहसन्देहकृन्नासिकामौक्तिके सर्वमन्त्रात्मिके सर्वविश्वात्मिके कालिके मुग्धमन्दस्मितोधार वक्त्रस्फुरद्भोगताम्बूलकर्पूर कण्ठोत्करे ज्ञानमुद्राकरे सर्वसम्पत्करे पद्मभास्वत्करे श्रीकरे कुन्दपुष्पद्युतिस्निग्धदन्तावली निर्मलालोलकल्लोल सम्मेलनश्मेरशोनाधरे चारुवीणाधरे पक्वबिम्बाधरे सुललितनवयौवनारम्भचन्द्रोदयोद्वेललावण्यदुग्धार्णवाविर्भवत्कम्बुभिप्लोग भृत्कन्दरे सत्कलामन्दिरे मन्तरे दिव्यरत्नप्रभामन्तश्चन्नहारादिभूषा समुद्योदमान नवद्यांशशोभे शुभे रत्नकेयूररश्मिच्छडा पल्लव प्रोलसद्धोर्लधाराजिते योगिभिः सेविते पूजिते विश्वदिग्मण्डलव्याभिमाणिक्यतेजस्फुरत्कङ्गणालङ्कृते विप्रमालङ्कृते साधुभिः सत्कृते रासरारम्भवेना समुज्जृम्भमानारविन्दप्रतिद्वन्द्विवाणीद्वये सन्दोद्भद्वये अद्वये दिव्यरत्नोर्मिलादिदिस्तोमसन्ध्यायमानाङ्गुलीपल्लवोद्यन्नकेन्दूपरा प्रभामण्डले सन्नुताकण्डले चित्प्रभामण्डले प्रोलसत्कुण्डले पारनामन्मध्यवल्लीवलिच्छेदवीची समुल्लेस सन्दर्शितागार सौन्दर्यरत्नाकरे वल्लकीभृत्करे किङ्कर श्रीकरे हेमकुम्भोभमोत्तुङ्गवक्षोज वारावदम्रे त्रिलोकावनम्रे लसद्वृद्धगम्भीरनाभिः सरस्तीरशैवालशङ्कागरश्याम रोमावळीभूषणे मञ्जुसम्भूषणे। सुरुचिरनवरत्नपीठस्थिते सुस्थिते रत्नसिंहासने रत्नपद्मासने शङ्खपद्मद्वयो भाषिते तत्र विघ्नेशदूर्वावटुक्षेत्रबालैर्युते मत्तमातङ्गकन्यासमूहान्विते मञ्जुळामेनकाद्यङ्गनामानिते भैरवैरष्टभिर्वेष्टिते देवि वामाद्यभिः संश्रिते शक्तिभिः सेविते दात्रिलक्ष्म्यादिशक्त्यष्टकैः संयुते मातृकामण्डलैर्मण्डिते भैरवी संवृते यक्षगन्धर्वसिद्धाङ्गनामण्डलैरर्चिते पञ्चबाणात्मिके पञ्चबाणेन रत्याशसम्भाविते। इति बाजा वसन्तेन सानन्दिते जाम्परं श्रेयसे कल्पसे योगिनं मानसे द्योतसे छन्दसा मोजसा भ्राजसे गीतविद्या विनोदादितृष्णेन कृष्णेन सम्पूज्यसे भक्तिमश्चेदसा वेदसा स्तूयसे वृष्य विश्वहृद्येन वाद्येन विद्याधरै गीयसे श्रवणहरणदक्षिणक्वाणया वीणया किन्नरैर्गीयसे यक्षगन्धर्वसिद्धाङ्गनामण्डलैरर्च्यसे सर्वसौभाग्यवाञ्छावधिभिर्वधूभिः सुराणां समाराध्यसे सर्वविद्याविशेषात्मकं चाडुघातासमुच्चाडनं गण्डमुल्मूलोल सद्वर्णराजित्रयं कोमलं श्यामलोधारवक्षद्वयं धुण्ड शोभादिधूरीभवत्किं शुकं तं शुकं लवालयन्ती परिक्रीडसे पाणिपद्मद्वयेनम् अक्षमालामपि स्फाटिकीं ज्ञानसारात्मकं पुस्तकं चाङ्गुशम् अम्भशमाबिभ्रदीयेन संचिन्त्यसे तस्य वक्त्रान्तराद्गत्य पद्मात्मिका भारतिः निःसरेत् येन वा भावका भाकृतिर्भाव्यसे तस्य वश्या भवन्ति स्त्रियः पुरुषः येन वाशाद्कुम्भद्युतिर्भाव्यसे सोऽपि लक्ष्मी सहस्रैर्परिक्रीडते। किं न सिद्ध्येद्वपुश्यामलं कोमलं चन्द्रचूडान्वितं धावकं ध्यावतस्तस्य चूडामणिं पद्मासनं भूतलं तस्य गीर्देवता किं करि तस्य आज्ञाकरी। श्रीः स्वयं आज्ञाकरी। श्रीः स्वयं सर्वतीर्थात्मिके सर्वमन्त्रात्मिके सर्वतन्त्रात्मिके सर्वपीठात्मिके सर्वसर्वात्मिके सर्वगत्यात्मिके सर्वविद्यात्मिके सर्वयोगात्मिके सर्वनादात्मिके सर्वशब्दात्मिके सर्वविश्वात्मिके सर्वदीक्षात्मिके सर्वात्मिके सर्वगे हे जगन्मातृके पाहि मां देवि तुभ्यं नमः। नमो देवि तुभ्यं नमः।